नमस्कार मित्राणि, शुभ संध्या। संस्कृत भाषा अत्यंत सरला भाषा, पुनश्च एतस्य साहित्यमपि अत्यन्तं सुसमृद्धं भवति। इति पश्यामः चेत् संस्कृत साहित्य क्षेत्रे गद्यानाम् अत्यन्तं महत्वपूर्णम् अस्ति। अतः अद्य वयं चर्चां कुर्मः संस्कृत गद्य शिक्षण सम्पर्के। पश्यामः गद्य शिक्षणस्य उद्देश्यं किम् अस्ति, गद्यं नाम किं, गद्य शिक्षणस्य कानि कानि सोपानानि सन्ति, पुनश्च गद्य शिक्षणे याः समस्याः समागच्छन्ति तासां समस्यानां निवारणम् अस्माभिः कथं करणीयम्। ते प्रारम्भं कुर्मः एव। ततः पूर्वं वयं संस्कृत मनोवैज्ञानिक सम्पर्के, संस्कृत भाषा मनोवैज्ञानिक सम्पर्के वयं बहुषु वीडियोषु चर्चां कृतवन्तः। यदि तत् सर्वं न दृष्टवन्तः, उपरि ऐ बटन् मध्ये अस्ति लिंक्, तत्र गत्वा द्रष्टुम् अर्हन्ति। इतोपि प्रत्यहं मॉक टेस्ट अपि चलति। ह्यः अपि अस्माकं मॉक टेस्ट आसीत्, तस्य लिंक् अपि डिस्क्रिप्शन् मध्ये अस्ति। यदि भवन्तः इदानीं पर्यन्तं प्राक्टिस् सेट् मध्ये अथवा मॉक टेस्ट मध्ये भागं न गृहीतवान्, इदानीं नेतुम् अर्हन्ति एव। तर्हि प्रारम्भं कुर्मः एव। संस्कृत भाषा शिक्षण विधिं यदि पश्यामः, साहित्य शिक्षण विधिमपि पश्यन्तु, सर्वत्र द्विधा शिक्षण विधिः एव प्रचलति। एका भवति प्राचीन विधि, अन्य एका भवति नवीन विधि। तर्हि प्राचीन विधि मध्ये कः पद्धतयः सन्ति आसन् इत्युक्ते प्रारम्भिकसमये परम्परागत पद्धति, तत्र मौखिक पद्धतिः आसीत्। मौखिक रूपेण तत्र लेखनस्य एव परम्परा एव न आसीत्। पारायण पद्धतिः आसीत्, प्रातःकाले पारायणम् इत्यादिकं तत्र भवति स्म। पुनश्च प्रश्नोत्तर विधि, कथाकथन विधि, व्याख्या विधि, अन्ते अस्ति भण्डारकर विधि। भिन्न विषयाः सन्ति एव। प्राचीनकाले यदि पश्यामः चेत् अस्माकं संस्कृत शिक्षणं नाम एतासां विधीनां मध्ये एव संश्लिष्ट आसीत्। प्राचीनकाले गद्यम् इत्युक्ते किम् आसीत्, यथा इदानीन्तकाले वयं पश्यामः आधुनिककाले गद्यम् इत्युक्ते किम्, एकः पञ्चतन्त्रतः एका कथा भवति। विद्यालयस्तरीयविषये वदामि। पुनश्च पद्यम् इत्युक्ते पञ्चसुभाषितानि भवन्ति। इतोपि गद्यविषये पश्यामः चेत् किमपि आङ्ग्लविषये अथवा अन्य कस्मात् विषयात् किञ्चित् अनुवादं कृत्वा एकं विषयं स्थापयन्ति। एतादृशगद्ये साम्प्रतिककाले एव दृश्यते विद्यालयस्तरे। महाविद्यालयस्तरे पश्यामः चेत् अभिज्ञानं, शाकुन्तलं, नाटकात् अर्थम्, अथवा पुनश्च भिन्नभिन्नरूपेण एव स्थापयन्ति। वासवदत्तातः अर्थं स्थापयन्ति। स्वप्नवासवदत्तम् इति नाटकं कुत्रचित् महाविद्यालयेषु पाठयन्ति। अतः पूर्वकाले तथा न आसीत्। गद्यम् इत्युक्ते सम्पूर्णं यजुर्वेदं पठतु। गद्यं पठितुं, संस्कृतगद्यं पठितुम् इच्छति चेत् तत्र सम्पूर्णसंस्कृतसाहित्यं तत्रैव संश्लिष्टं भवति। अतः प्राचीनकाले भिन्नपरम्परा आसीत्, भिन्नविधिः आसीत्। इदानीं नवीनकाले कः विधयः सन्ति, प्रत्यक्षविधिः, पुनश्च पाठ्यपुस्तकविधिः, विश्लेषणविधिः, पुनश्च संयुक्त अथवा समाहारविधिः। एताः विधयः एव इदानीन्तन समाजे संस्कृतगद्यशिक्षणार्थमेव संश्लिष्टाः सन्ति। साम्प्रतिककाले पश्यामः चेत् गद्यशिक्षणार्थं पद्धतिद्वयमेव प्रचलति। एका अस्ति प्रत्यक्षपद्धतिः, अपरमेकं यदि अधिकाधिकप्रयोगो भवति विद्यालयस्तरे तद् भवति भण्डारकरपद्धतिः अथवा व्याकरण अनुवादपद्धतिः। एता पद्धतीनां विषये सामान्यरूपेण ज्ञातवन्तः। इदानीं गद्यम् इत्युक्ते किं, के गद्याः सन्ति एव एतस्मिन् विषये सामान्यरूपेण पश्यन्तु। गद्यम् इत्युक्ते सामदेवस्य कथासरितं भवतु, अथवा दण्डेः दशकुमारचरितं, पुनश्च अवन्ति सुन्दरी कथा, बाणभट्टस्य कादम्बरी हर्षचरितं भवतु, अथवा शुभेन्दुः वासवदत्ता भवतु, धनपालस्य तिलोकमञ्जरी, बाधितसिंहस्य गद्यचिन्तामणि, मेरुतुङ्ग आचार्यस्य प्रबन्धचिन्तामणि, अम्बिका दत्तव्यासस्य शिवराजविजयम्। एतादृशानि गद्यखण्डाः अस्माकं संस्कृतसाहित्ये एव सन्ति एव। प्रायतः भवन्तः कथासरितं भवतु, अथवा दशकुमारचरितं, कादम्बरी, हर्षचरितं, वासवदत्त इत्यादि विषये तु जानन्ति एव, किन्तु एते विषयाः अपि अधिकाधिक अपि गद्यसाहित्ये सन्ति। प्रयोगः अथवा पाठनम् अधिकाधिक न भवति। सम्प्रति पश्यामः गद्यसाहित्यम् इत्युक्ते किम्, इतोपि किञ्चित् स्पष्टरूपेण जानीमः। इदानीं तु केचन पुस्तकानां विषये अस्माकं चर्चा जाता। गद्यसाहित्यम् इत्युक्ते किम्, संस्कृतसाहित्यं यदि पश्यामः चेत् संस्कृतसाहित्यं द्विविधं भवति। एकमस्ति गद्यम्, अन्यमेकं भवति पद्यमेव। गद्यस्य एव एकः अंशः भवति, तत्र नाटकं समागच्छति। अतः संस्कृतसाहित्यं यदि पश्यन्ति चेत् तत्र संस्कृतसाहित्यं द्विविधं भवति। एकमस्ति गद्यम्, अन्यमेकमस्ति पद्यम्। गद्यानां विषये तु अहम् उक्तवान् एव। पद्ये के आगच्छन्ति, रघुवंशः, ऋतुसंहारः, एते पद्यक्षेत्रे समागच्छन्ति एव। गद्यमपि द्विविधम् अस्ति। एकमस्ति दृश्यम्, अन्यमेकमस्ति श्रव्यम् एव। यदि वदामः चेत् अहं यद् वदामि तदपि गद्यम् इति चिन्तयन्तु एव।
यतोहि तत् किमस्ति श्रव्यमेव अस्ति। दृश्यम् इत्युक्ते किं नाटकानि एव, यत् वयं पश्यामः तदेव नाटकम्। अतः गद्यसाहित्यमपि द्विविधं, दृश्यं पुनश्च श्रव्यं। ततोपि अग्रे अपि अस्ति गद्यसाहित्यसम्पर्के एकं वाक्यमपि अस्ति, ब्रूतबन्धरहितं वाक्यं गद्यं। ब्रूतबन्धरहितम् इत्युक्ते किम् एकवारम् अवगच्छन्तु। ब्रूतबन्धरहितं, रहितम् इत्युक्ते तु जानन्ति एव, विना इति। ब्रूतबन्ध इत्युक्ते छन्दहीन। यद् वाक्यं छन्दयुक्तं नास्ति तदेव गद्यम् इति उच्यते एव मित्राणि। गद्यं नाम किं? ब्रूतबन्धरहितं गद्यं, ब्रूतबन्धसहितं पद्यं। यत्र छन्दानां प्रयोगः न भवति, छन्दस्य प्रयोगः यत्र न भवति तदेव गद्यम् इति उच्यते। यदि पश्यामः चेत् गद्य इति पदः गद् धातुः यत् प्रत्ययस्य योगेन गद्यशब्दः निष्पन्नः भवति। गद् धातुः अस्ति, अनन्तरं यत् प्रत्यय, एतयोः मेलनेनैव गद्य इति पदमेव निष्पन्नः भवति। इतोपि गद्यसम्पर्के किम् अस्ति? सरलं व्यवहारिकं वाक्यं गद्यम् इति उच्यते। पश्यामः चेत् अस्माकं व्यवहारवाक्यं यदि सरलम् अस्ति, बोधगम्य भवति चेत् तदेव गद्यम् इति उच्यते। कदाचित् इदानीं तु केचन मूर्धन्यपण्डिताः सन्ति, व्यवहारेषु अपि क्लिष्टशब्दानां प्रयोगं कुर्वन्ति, किन्तु यदि ब्रूतबन्धरहितं भवति चेत् एव तदेव गद्यम् इति भवति, अन्यथा पद्यम् इति एव वक्तुं शक्नुमः एव। अतः किमत्र उल्लिखितं भवति? अतः वक्तुं शक्नुमः एव ब्रूतबन्धरहितं वाक्यं गद्यमेव भवति। सरलं व्यवहारिकं भवति चेत् तदपि गद्यमेव उच्यते। संस्कृतसाहित्ये अपि एकं वाक्यं प्रसिद्धं भवति, गद्यं कवीनां निकषं वदन्ति इति। इत्युक्ते गद्यकवीनां निकषं वदन्ति इति एकं वाक्यम् अपि प्रसिद्धं भवति एव। प्रारम्भिकसमये वयं गद्यं कुत्र द्रष्टुं पारयामः इत्युक्ते यजुर्वेदे। यजुर्वेदे वयं गद्यानां प्रयोगः, गद्यस्य प्रयोगं द्रष्टुं पारयामः। गद्ययुक्तं यजुर्वेदः इति अपि वाक्यं प्रसिद्धम् अस्ति एव। गद्यस्य उद्देश्यं यदि पश्यामः चेत् सामान्यतया एकम् उद्देश्यमपि तत्र भवति, स्पष्टकथनं सरलतया स्वभावं प्रकटनं। स्वभावप्रकटनम् इत्युक्ते गद्यस्य सामान्यम् उद्देश्यम् अस्ति इति किं? न स्पष्टकथनं, यत् वदामः तत् स्पष्टरूपेण वक्तव्यं। तत्र प्रहेलिकासदृशं रूढीनां प्रयोगं कृत्वा न वक्तव्यं। यद् वक्तव्यं तत् साक्षात् एव वक्तव्यं। स्पष्टकथनं पुनश्च सरलतया स्वभावप्रकटनं। स्पष्टरूपेण वक्तव्यं, सरलतया अपि वक्तव्यम्। एतदेव भवति गद्यकथनस्य वा गद्यशिक्षणस्य उद्देश्यं भवति एव। अग्रे पश्यन्तु गद्यस्य प्रकारभेदः। अस्माकं गद्यं यदि पश्यामः चेत् संस्कृतसाहित्यस्य त्रिषु भागेषु एव संस्कृतस्य गद्यसाहित्यं विभक्ताः भवन्ति एव। प्रारम्भिकसमये अस्ति वैदिकगद्यसाहित्यं, वैदिकगद्यसाहित्यस्य द्वितीय अस्ति एव पौराणिकगद्यसाहित्यं, तृतीय अस्ति शास्त्रीयसाहित्यं। वैदिकगद्यसाहित्यं किं किम् आगच्छति? आरण्यक, वैदिककालस्य ये साहित्यं भवति, यत् साहित्यं भवति, यथा आरण्यकं वैदिककालस्य अस्ति, उपनिषदाः वैदिकसाहित्यस्य अन्तर्भुक्तः भवति। पौराणिकगद्यसाहित्यम् इति पश्यामः चेत् वैदिकलौकिकगद्योः समावेशं। वैदिककालात् किञ्चित् पुनश्च लौकिककालात् किञ्चित् एव पौराणिकगद्यसाहित्यमध्ये एव परिदृश्यते। शास्त्रीयसाहित्यम् इत्युक्ते लौकिकसाहित्यम्, इदानीन्तनसाहित्यं के भवन्ति इत्युक्ते अर्थशास्त्रं भवतु, यदस्ति चाणक्यस्य अर्थशास्त्रं, पुनश्च कादम्बरी, हर्षचरितम्, एते सर्वे एव भवन्ति गद्यसाहित्यस्य उदाहरणानि एव। संस्कृतगद्यस्य विशेषतां सम्प्रति पश्यन्तु एव। संस्कृतसाहित्यस्य गद्यस्य विशेषता भवति एतत् समास बहुल शैलीयुक्तः भवति, समासेन युक्तः भवति। यथा राज्ञ पुरुषः इति वाक्यमस्ति, अथवा वृक्षस्य अध इति वाक्यमस्ति, इदानीं समासः तत्र भवति। यथा वृक्षोऽध जनः वसति इत्युक्ते वृक्षस्य अधः जनः उपविशति। अनेन किं भवति? वाक्यमपि अस्माकं संक्षिप्तः भवति। यत्र दीर्घकायवाक्यस्य वाक्यं न वक्तव्यम्, अत्र वाक्यं लघु भवति। पुनश्च भावयुक्त, सारयुक्त अपि भवति, बहु न वक्तव्यं। यदि समासः कुर्मः चेत् बहु न वक्तव्यं भवति एव। अतः वक्तुं पारयामः एव दिवसस्य क्षये, दिवसक्षये इति तत्र भवति। कथनस्य अभिप्रायः सिंहचित्रितम् आसनं सिंहासनं। कथनस्य अभिप्रायः अत्र विशालं वाक्यम् अस्ति, किन्तु तत्र संक्षिप्तीकरणम् एव करोति समासरूपेण वा गद्यसाहित्यम् एव। अतः गद्यसाहित्यं
किं भवति अस्माकं समासबहुलं भवति, पुनश्च समासयुक्तकारणात् तत् संक्षिप्त भवति, इतोपि तत् सारयुक्तम् अपि भवति, सम्पूर्णविषयस्य अपि सारयुक्तम् अपि भवति संक्षिप्तिकारणात्, समासप्रयोगकारणात् एव संक्षिप्तं भवति। पुनश्च पश्यन्तु भाषातत्त्वानां ज्ञानं, अत्र वयं किं प्राप्नुमः, भाषातत्त्वानि अपि वयं प्राप्नुमः, भाषातत्त्वानां ज्ञानमपि इतः प्राप्तं भवति। पुनश्च संस्कृतगद्यसाहित्ये वा संस्कृतगद्ये गद्यपद्ययोः सम्मिश्रणम् अपि अत्र परिदृश्यते एव, गद्यम् अथवा पद्यम् उभयोः अपि अत्र मेलनम् अपि वयं द्रष्टुं पारयामः एव। इत्युक्ते संस्कृतगद्यम् अस्माकं समासबहुलम् अस्ति, येन कारणेन विषयसंक्षिप्तिः भवति, पुनश्च सारयुक्तः भवति, पुनश्च भाषातत्त्वानाम् अपि ज्ञानं भवति, बहु नूतनानां शब्दानाम् अपि इतः ज्ञानं प्राप्तिः अपि भवति। अत्रापि वयं गद्येषु अपि सुभाषितानां श्लोकानाम् अपि वयं नाम किं दर्शनम् अपि प्राप्नुमः, गद्ये अपि पद्ययोः सम्मिश्रणम् अपि भवति। विचारविनिमय सिद्धान्तयोः वर्णनस्य उचितमाध्यमम्, अस्माकं मनसि यत् चिन्तनम् अस्ति तस्य चिन्तनस्य विचारविनिमयं चिन्तनस्य अभिप्रेरणार्थं किम् अत्यन्तम् आवश्यकं, गद्यस्य आवश्यकं भवति। अहं यत् वदामि तद् यदि पद्ययुक्तं कृत्वा वदामि चेत् अपि कदाचित् कष्टदायकं भवति। केवलं संस्कृतस्य इति न, भवन्तः अपि ओडिया भाषायाः, मातृभाषा भवति ओडिया भाषा, अस्माकं ओडिया भाषायाः गद्यं सरलम् अथवा पद्यं सरलं चिन्तयन्तु। वयम् अस्माकं भावं कया भाषया प्रकटयामः, वयम् अस्माकं भावमपि गद्यद्वारा एव प्रकटयामः। अतः वक्तुं पारयामः विचारविनिमयार्थम् अस्माकं मनसि यत् चिन्तनम् अस्ति तस्य सम्प्रेषणार्थं, सम्प्रेषणं नाम प्रेषणाय, अग्रे प्रेषणाय गद्यम् एव अस्माकं कृते सर्वाधिकं महत्त्वपूर्णं भवति एव, संशयः नास्ति एव। अत्र गद्यशिक्षणस्य उद्देश्यं पश्यन्तु इतोपि अस्ति, भाषाज्ञानबुद्धिकरणम् एतस्य मुख्यलक्ष्यम् अस्ति। इत्युक्ते शब्दभण्डारस्य बुद्धिः अत्र आगच्छति, अस्माकं चिन्तनशक्तेः बुद्धिः आगच्छति, नूतन शास्त्राणां ज्ञानम् आगच्छति। भाषाज्ञानबुद्धिः, भाषाज्ञान कया द्वारा भवति इत्युक्ते प्रारम्भिकसमये एव गद्यद्वारा एव भवति। उद्देश्यं किम् अस्ति, ग्रहणम् अभिव्यक्ति। संस्कृत गद्यपाठनस्य अन्यमेकम् उद्देश्यं किम् अस्ति, भावग्रहणं पुनश्च अभिव्यक्ति। अहं यत् वदामि गद्यद्वारा वदामि, अहं पद्यद्वारा न वदामि, गद्यद्वारा वदामि, अतः भवन्तः भावं ग्रहणं कुर्वन्ति। बहवः एव दूरभाषं कृत्वा अथवा वाट्सप् द्वारा अपि शङ्काः अपि पृच्छन्ति एव, स्वस्य शङ्का निवारणार्थमपि भवन्तः गद्यस्य एव प्रयोगं कुर्वन्ति। सम्पूर्ण विश्व, अखिल विश्वे भवन्तः द्रष्टुम् अर्हन्ति, अखिल ब्रह्माण्डे सर्वत्र एव गद्यस्य प्रयोगः भवति। कारणं किं नाम एषा समीचीना पद्धतिः भवति, भावग्रहणं पुनश्च अभिव्यक्तिनिमित्तं। सम्प्रति अग्रे पश्यामः एव, गद्यशिक्षणस्य अन्य उद्देश्यानि सन्ति, उद्देश्यं तु बहूनि सन्ति एव। एते अपि उद्देश्यानि सन्ति। संस्कृतगद्य आग्रहसृष्टिः, शिक्षणक्षेत्रे गद्यस्य उद्देश्यं किम् अस्ति, गद्यसाहित्यस्य नाम संस्कृतगद्य आग्रहसृष्टिः। यतोहि कोमलमती छात्राः सन्ति, कदाचित् ते पठितुं संस्कृतं न इच्छन्ति, अतः तादृशान् गद्यान् तेषां पुरतः नाम उपस्थापनीयं, यान् गद्यां दृष्ट्वा ते पठितुम् इच्छुकाः भविष्यन्ति। अतः संस्कृतगद्ये आग्रहसृष्टिः एतत् प्रथमविकल्पः अस्ति। शब्दकोशेन सह परिचयः, द्वितीयविषयः अस्ति शब्दकोश, डिक्शनरी, तेन सह अपि परिचयं करणीयम् अस्माकं। कथं करणीयं, शब्दकोशेन सह पाठनकाले अस्माकं यदि कश्चन कष्टशब्दः आगच्छति तस्मिन् काले वयं किम् अस्माभिः किं करणीयः इत्युक्ते तत्र पर्यायवाची विधेः प्रयोगः करणीयः अथवा विपरीत विलोम शब्दविधेः प्रयोगः करणीयः। अनेन छात्रः अपि चिन्तयति, अरे शिक्षकः किं विलोम शब्दविधेः सत् न जानाति विलोम विधि किम् अस्ति, शिक्षकः अपि एतस्य प्रयोगं करोति, अहमपि करोमि। शिक्षकस्य सविधे एतत् नाम शिक्षकः एते शब्दाः जानाति, अतः वयमपि जानीमः, अतः सः अपि शब्दानां सङ्ग्रहं करोति, तस्य अर्थं ज्ञातुम् अपि इच्छति एव। अतः द्वितीयम् अन्यमेकम् उद्देश्यं भवति शब्दकोशेन सह परिचयः इति। परवर्ति पश्यन्तु, प्राचीननवीनसाहित्येन सह परिचयः इत्युक्ते यथा रामायणं ग्रन्थं भवन्तः पश्यन्तु, वाल्मीकिविरचितं रामायणं पुनश्च विविधासु भाषासु अनुदितं रामायणं मध्ये को भेदः एव। अतः अस्माकं गद्यं तथैव पाठनीयम्, अस्माकम् उद्देश्यं तथैव भवेत् यत् प्राचीननवीनसाहित्येन सह तेषां नाम छात्रस्य परिचयः स्यात् एव। यदि प्राचीननवीनसाहित्यं यदि सः पठितुम् इच्छति नाम इच्छति तथैव अस्माकं प्रयासः करणीयः एव।
हाँ, प्राचीन वाल्मीकि रामायणं पठेयुः, पुनश्च कालिदासस्य अपि रामायण सन्दर्भीय रघुवंशमपि पठेयुः एव। तथैव अस्माकं प्रयासः करणीयः एव। तदपि अस्माकम् एकम् उद्देश्यम् अस्ति। विद्यार्थीनां कृते गद्य पठनद्वारा नैतिकज्ञानस्य वृद्धिः भवति। ये विद्यार्थिनः भवन्ति तेषां नैतिकज्ञानस्य बुद्धिः भवति। पुनश्च बौद्धिकमानसिकस्तरे अपि अभिवर्धनं भवति। यथा नैतिक सामान्य यथा छात्रान् वयं पाठयामः रामायणं महाभारतं पञ्चतन्त्रकथा, एतः यदि संस्कृतसाहित्यात् पाठयामः तर्हि तेषाम् अनेन किं भवति, नैतिकज्ञानस्य बुद्धिः भवति। बौद्धिकमानसिकस्तरे अपि ते जागरूकाः अपि भवन्ति। अतः आर्यभट्टस्य जीवनं पाठयितुं शक्नुमः, आर्यभट्टस्य भौगोलिकशास्त्रं पाठयितुं शक्नुमः, इतोपि बहवः विषयाः सन्ति। खगोलशास्त्रविषये पाठयितुं शक्नुमः, कणादस्य अपि विषये पाठयितुं शक्नुमः। अतः अत्र संशयः नास्ति एव। राष्ट्रीयभावनां जागरणीया अत्यन्त महत्वपूर्ण विषयः अस्ति एव, यतोहि NCF 2005 मध्ये अपि उल्लिखितः अस्ति, पुनश्च NEP नेशनल एजुकेशन पॉलिसी 2020 मध्ये अपि एतस्मिन् विषये उल्लिखितः अस्ति यत् राष्ट्रीयभावना जागरणीयं। छात्राः संस्कृतं नाम विषयं पठन्ति, पाठं पठन्ति, किन्तु राष्ट्रं प्रति तेषां स्नेहभावना नास्ति, राष्ट्रं प्रति तेषां प्रीतिः नास्ति, राष्ट्रे तेषां प्रीतिः नास्ति। अतः अस्माकं विषयः अपि तादृशः भवेत् येन ते किं करिष्यन्ति नाम राष्ट्रं प्रति, राष्ट्राय तेषां स्पृहा आगमिष्यति। अन्यथा इदानीं वयं द्रष्टुं पारयामः JNU मध्ये तादृशाः अपि जनाः सन्ति, राष्ट्रे अस्माकं भारतदेशे पठन्ति, तथापि भारत तेरे टुकड़े टुकड़े होगा एवं अपि वदन्ति। अतः विषयः अपि अस्माकं तादृशः स्थापनीयः येन राष्ट्रीयभावना सृष्टि भविष्यति। ते अग्रिमदिवसे राष्ट्रं प्रति स्नेहभावं प्रदर्शयिष्यन्ति। भाषणलेखने दक्षता बुद्धिः अन्यम् एकम् उद्देश्यम् अस्ति। ते भाषणे अपि सक्रिया भवेयुः, सिद्धा भवेयुः, पुनश्च लेखने अपि सिद्धा भवेयुः। तथैव अपि दक्षता अपि तेषां वर्धनीयं। रचना अभिबुद्धिकौशलस्य अपि वृद्धिः। परवर्ती काले तेषां संरचनात्मक ज्ञानस्य वृद्धिः भवेत्, पुनश्च अभिव्यक्ति अपि ते यथा करिष्यन् तदर्थमपि अस्माकं प्रयासः करणीयः एव। अतः एतानि एव केचन कानिचन अस्माकम् उद्देश्यानि सन्ति गद्यशिक्षणस्य। प्रमुखरूपेण पश्यामः चेत् प्रत्येकबिन्दुः अत्र अत्यन्तं महत्त्वपूर्णं भवति। अतः एतस्य PDF तु अहं प्रेषयिष्यामि, चिन्ता नास्ति, तथापि एतस्य स्क्रीन्शाट् अपि भवन्तः स्वीकर्तुमपि अर्हन्ति एव। इदानीम् अग्रे अपि वयं पश्यामः। प्राथमिकस्तरे विद्यालयस्तरे किं लक्ष्यमस्ति, इदानीं तु उद्देश्यानां सम्पर्के चर्चा जाता एव, तथापि प्राथमिक माध्यमिक उच्चस्तरे किं किं लक्ष्यं सामान्यरूपेण चर्चां कुर्मः एव। प्राथमिकस्तरे इत्युक्ते षष्ठी सप्तमी अष्टमी कक्षायाः छात्राणां कृते संस्कृतगद्यपाठनस्य किं लक्ष्यमस्ति, यदा किम् उद्देश्यमस्ति। क्षणमेकं पदबन्धानां प्रवाहेण पठनं, तेषां शुद्ध उच्चारणं ज्ञानं। प्राथमिकस्तरे उद्देश्यं भवति नाम शब्दपदयोः सम्यक् उच्चारणं, वर्णपदयोः सम्यक् रूपेण उच्चारणम्, उभयोः मध्ये सम्यक् पार्थक्यं संस्थाप्य उच्चारणम्। एतद् अस्माकं मुख्यम् एकम् उदाहरणं भवति, उद्देश्यं भवति। द्वितीये विरामचिह्न अनुसारेण नाम पठनं। तृतीय अस्ति छात्राणां शब्दकोशस्य बुद्धिः अपि। नूतनशब्दानाम् अर्थ अवगमनस्य तेषाम् उचितप्रयोगं करणीयं। यदि कश्चन नूतनः शब्दः अस्ति चेत् नूतनशब्देन सह छात्राणां जीवने प्रयोगः, वाक्ये प्रयोगः, तदर्थमपि प्रयासः करणीयः। छात्रेषु संस्कृतसाहित्यं प्रति रुचि उत्पादनम्। एते एव केचन किं भवन्ति अस्माकं प्राथमिकस्तरीयछात्राणां कृते उद्देश्यं भवति। माध्यमिकस्तरे किं लक्ष्यं भवति, शब्दानां शुद्ध उच्चारणस्य क्षमता उत्पादनं। यथा छात्राः शुद्धरूपेण शब्दानाम् उच्चारणं करिष्यन्ति तदर्थम् अस्माकं प्रयासः स्यात्। पुनश्च छात्राणां शब्दसुक्तिकोशस्य विकासः इत्युक्ते शब्दभण्डारस्य विकासः। परवर्ती विकल्पः अस्ति लेखकानां विविधगद्यशैलीभिः परिचयप्रदानं। ये विविधाः लेखकाः सन्ति तेषां लेखैषः बहवः लेखकाः सन्ति, भिन्नभिन्नलेखकानां भिन्नं चिन्तनमस्ति, भिन्नशैली भवति। अतः प्रत्येकलेखकस्य शैलीभिः परिचयप्रदानं। छात्रेषु कल्पनाशक्तेः सर्जनात्मकशक्तेः विकासः। अपरं लक्ष्यं भवति माध्यमिकस्तरे कल्पनाशक्तिः पुनश्च सर्जनात्मकशक्तिः।
चिन्तयित्वा लेखनं मुख्यं भवति एव लेखने, लेखनकौशले। अतः छात्रेषु कल्पनाशक्तेः सर्जनात्मकशक्तेः च विकासः करणीयः। छात्रेभ्यः भाषायाः व्यावहारिकज्ञानं प्रदानं। परवर्ती बिन्दुः भवति छात्राणां कृते भाषायाः व्यावहारिकज्ञानं प्रदानं, तदपि अस्माकम् एकम् उद्देश्यं भवति। परवर्ती बिन्दुः अस्ति तुलनात्मक आलोचनात्मक दृष्ट्या विकासः। यथा छात्राणां तुलनां करिष्यन्ति, एकः लेखकः अस्ति, तेन सह अन्यस्य लेखकस्य परिचयं तुलनां, यथा ओडिया भाषायाः संस्कृतस्य कालिदासः, पुनश्च ओडिया उत्कलभाषायाः भञ्जदेवः, उपेन्द्रभञ्ज, एतयोः मध्ये तुलनां करणीयम्। अतः कथम् एतत् सर्वं भवति, आलोचनां, तुलनम्, एतदपि कथं सः करिष्यति, तदर्थमपि अस्माकं लक्ष्यं भवेत् एव। सम्प्रति पश्यन्तु, प्राथमिक अभवत्, माध्यमिक अभवत्, इदानीम् उच्चस्तरे स्नातकोस्तरे, स्नातकोस्तरे अस्माकं किं लक्ष्यम् अस्ति? स्नातकोस्तरे प्रारम्भिकलक्ष्यं भवति संस्कृते भाव अभिव्यक्तेः क्षमता दृढीकरणं। छात्रा यथा कथञ्चित् अपि स्वस्य भावं प्रकटनं करिष्यन्ति, तदर्थम् अस्माकं छात्राणां क्षमतायाः विकासं करणीयं। परवर्ती बिन्दुः अस्ति संस्कृतगद्यस्य विविधशैलीनां ज्ञानपरिपोषणं। विविधाः शैल्यः सन्ति, अतः प्रत्येकशैलीभिः सह तेषां परिचयप्रदानं। कल्पना, तर्क, निरीक्षण, समीक्षाशक्तीनाम् उच्चस्तरीयविकासः। छात्राणां कल्पनाशक्तिवृद्धिः भवतु, तर्कशक्तिबुद्धिः भवतु, निरीक्षणमपि सम्यक्तया कुर्वन्तु, समीक्षामपि यथा कथञ्चित् ते करिष्यन्ति, तदर्थम् अस्माकं प्रयासः भवेत् एव। संस्कृतसाहित्यस्य अपरसाहित्येन सह तुलनात्मक अध्ययनस्य क्षमतायाः विकासः। संस्कृतसाहित्यं पुनश्च आङ्ग्लसाहित्यम्, अथवा संस्कृतसाहित्यं तमिळसाहित्यं, संस्कृतसाहित्यम् ओडियासाहित्यम्, एतयोः मध्ये तुलनां करणीयं, पुनश्च आलोचनं करणीयं। तदर्थम् अपि तस्य क्षमता यथा भवेत्, तदर्थमपि अस्माकम् एकं लक्ष्यं भवेत्। परवर्ती बिन्दुः अस्ति साहित्यिकप्रवृत्तिः सह परिचयानं, सर्जनात्मकशक्तेः च विकासः। ये नूतनाः साहित्यिकाः सन्ति, तैः साकं तेषां परिचयप्रदानं, पुनश्च रचनात्मकशक्तेः विकासः। पाठ्यक्रम अतिरिक्त संस्कृतसाहित्यपठनाय अपि अभिप्रेरणं। ये विषयाः केवलं संस्कृतसाहित्ये सन्ति, तेषां पठनं न, इतोपि पाठम् अतिरिच्य यत्किमपि विषयः अस्ति तस्य अपि ज्ञानं यथा भविष्यत् तेषां, तदर्थमपि अस्माकम् उच्चस्तरीय छात्राणां कृते उद्देश्यं भवेत् एव। इदानीं गद्यशिक्षणाय सोपानानां विषये पश्यन्तु। गद्यशिक्षणाय सोपानत्रयम् एव भवन्ति, त्रीणि सोपानानि भवन्ति। किं किं ते? पूर्वमपि उक्तवान्, प्रत्यक्षपद्धतिसमये प्रत्यक्षपद्धत्यां पूर्वं हर्वटीयपञ्चपद्धतिः आसीत्, इदानीं हर्वटीयपञ्चपद्धतिः किञ्चित् विकसितं रूपं वक्तुं पारयामः प्रत्यक्षपद्धतिः। पञ्चपद्धतीनां सामान्यीकरणम् अत्र त्रिषु पद्धतिषु भवति। अतः प्रत्यक्षपद्धतिः गद्यशिक्षणे एव भवति। अतः गद्यशिक्षणस्य सोपानसमये आलोचनां कुर्मः एव। प्रारम्भिकसमये उपक्रम अथवा प्रस्तावना, तदुपरान्त उद्देश्यकथनं एव भवति, उपस्थापनं भवति। उपक्रम अथवा प्रस्तावना, परवर्ती समय उद्देश्यकथनम् अथवा उपस्थापना, अन्ते अस्ति एव प्रस्तुतीकरणं पुनश्च प्रयोगः इति। उपक्रम अथवा प्रस्तावना नाम किं? पूर्वज्ञानेन सह संश्लिष्टः। यदि कश्चन बिन्दुः अस्ति, यदि विषयः अस्ति अस्माकं नवदेहली अथवा ओडिशा प्रदेशः इति विषयः अस्ति, उत्कलप्रदेशः इति छात्राणां विषये, अथवा जगन्नाथधाम पुरी इति। इदानीं जगन्नाथधाम पुरीं प्रति छात्राणां पूर्वज्ञानं किञ्चित् दातव्यं। यथा भारतस्य चतुर्षु धामेषु कः धाम श्रेष्ठः? छात्रा भिन्न भिन्न धामानां विषये वदति। कश्चन वदति द्वारिका, कश्चन एवं प्रकारेण कश्चन पुरी इति वदति। अनन्तरं वक्तुं पारयन्ति पुरी नगरम् अथवा पुरी जिल्ला कस्मिन् प्रदेशे अस्ति? तदा छात्राः वदन्ति ओडिशा प्रदेशे। ओडिशा प्रदेशस्य श्रेष्ठ देवः कः? तदा छात्राः वदन्ति जगन्नाथदेव। अनन्तरं वयं वक्तुं पारयामः जगन्नाथस्य वैशिष्ट्यविषये सम्प्रतिकसमये वयं चर्चां कुर्मः इति। अतः एतदेव भवति छात्राणां पूर्वज्ञानं। यतोहि छात्राः भिन्न भिन्न विषये चिन्तयन्ति कक्षां प्रति गमनात् पूर्वम्। अतः प्रारम्भिकसमये कांश्चन प्रश्नान् पृष्ट्वा एव तेषां मनोरञ्जनं करणीयम्, अनन्तरमेव कक्षां प्रारम्भं करणीयमेव। अनन्तरम् अस्ति उपस्थापना। विषयं तत्र वक्तव्यं। कः विषयः अस्ति? सम्पूर्णविषयं वक्तव्यं। यथा अहम् अत्र विषयस्य नाम उक्तवान्, अद्य वयं जगन्नाथस्य वैशिष्ट्यविषये चर्चां कुर्मः इति। अतः एतदेव भवति विषय उपस्थापनम् अथवा उपस्थापनम्, उद्देश्यकथनम्। अन्ते अस्ति एव प्रस्तुतीकरणम् अथवा प्रयोगः।
प्रस्तुतीकरणम् अथवा प्रयोगः अत्यन्तं महत्त्वपूर्ण अंशः अस्ति। यतोहि एतस्मात् सन्दर्भात् बहवः प्रश्नाः अपि भवन्ति, अतः एतस्मिन् सम्पर्के सामान्यरूपेण पश्यामः एव। प्रयोगः कथं भवति यथा प्रस्तुतीकरणं प्रारम्भिकसमये शिक्षकः आदर्शवाचनं करोति, तदुपरान्तं छात्राः अनुवाचनं कुर्वन्ति, पुनश्च छात्राणाम् अशुद्धिसंशोधनं भवति, काठिन्यनिवारणं भवति। सम्पूर्णगद्यसाहित्यस्य पाठयोजनामपि अहम् अग्रे अपि उपस्थापयिष्यामि। काठिन्यनिवारणार्थं काश्चन विधयः सन्ति। काठिन्यनिवारणं पश्यन्तु कथं करणीयं। काठिन्यनिवारणं प्रस्तावना जाता एव, अनन्तरम् उपस्थापनम् अभवत् एव, तदुपरान्तं प्रस्तुतीकरणं। प्रस्तुतीकरणे किम् अस्ति? अनुवाचनं, पुनश्च आदर्शवाचनम्, अशुद्धिसंशोधनपर्यन्तं चलति एव। तदुपरान्तं छात्राणां काठिन्यनिवारणं भवति। अनुवाचने शिक्षकः उचितविरामपदानां प्रयोगं कृत्वा अनुवाचनं करोति, अनन्तरं छात्राः आदर्शवाचनं कुर्वन्ति। आदर्शवाचनकाले यत्र यत्र अशुद्धिः भवति तत्र एव छात्रः अशुद्धिसंशोधनं करोति। काठिन्यनिवारणं तदुपरान्तं पद्धतिः अस्ति। छात्राणां काठिन्यनिवारणं कथं करणीयं? पदच्छेदो पदार्थ उक्ति विग्रहो वाक्ययोजना पूर्वापरसमाधानं व्याख्यानं पञ्चलक्षणम्। इत्युक्ते विषयस्य यदि भवन्तः व्याख्यानं कर्तुम् इच्छन्ति तदर्थं पञ्चयोजनाः सन्ति। प्रारम्भिकसमये किमस्ति? पदच्छेदः, पदस्य विच्छेदं कर्तुं शक्नोति। द्वितीय अस्ति पद अर्थ उक्ति, पदस्य अर्थमपि वक्तुं पारयति। विग्रह, यदि समस्तपदः अस्ति चेत् तत्र विग्रहवाक्यं कृत्वा वक्तुम् अर्हति। वाक्ययोजना, वाक्यनिर्माणं कृत्वा अपि वक्तुम् अर्हति। पूर्वापरसमाधानं, यदि तादृश कश्चन विषयः अस्ति तर्हि तस्मिन् विषये पूर्वविषये किञ्चित् अतीतघटनाविषये वक्तुम् अर्हति, अथवा भविष्यकाले किं भवति कथाद्वारा अपि समाधानं कर्तुम् अर्हति, अन्यथा अन्ते व्याख्याद्वारा। पदच्छेद, पदार्थोक्ति, विग्रहवाक्ययोजना, पूर्वापरसमाधानम्, एवं प्रकारेण पञ्चविधयः सन्ति एव। अतः काठिन्यनिवारणार्थमपि विधित्रयमपि उपयुक्ताः सन्ति। प्रारम्भिकसमये उद्बोधनविधि। उद्बोधन इत्युक्ते किं? छात्राणां मनोरञ्जनमपि अत्र भवति। अभिनयं कर्तुं शक्नुमः। यदि तादृशः कश्चन, यथा पाठनकाले आगच्छति एकः शब्दः उन्नतः इति। उन्नत इति शब्दस्य अर्थं भवति पागल ओडिया भाषया। सः विषयः पाठनकाले किं कर्तुं शक्नुमः? वयमेव अभिनयं कर्तुं शक्नुमः एव। चित्राणामपि प्रदर्शनं कर्तुम् अर्हामः। प्रतिलिपि मोडेल् अपि निर्मातुमपि शक्नुमः। पुनश्च क्रियापदप्रदर्शनम् अपि कर्तुं शक्नुमः। क्रियापदानि पाठयन्ति, अतः भवन्तः खादति, स्वयं भोजनस्य अभिनयं करोति, पिबति, शिक्षकः स्वयं तत्र पानस्य अभिनयं करोति। अतः वक्तुं शक्नुमः एव उद्बोधनविधिद्वारा शिक्षणम् अथवा काठिन्यनिवारणं सरलं भवति। प्रवचनविधि, परवर्ती बिन्दु विधिः अस्ति प्रवचनविधि। प्रवचनविधिमध्ये किं भवति? अनुवादः भवति, अथवा आभिधानिकव्यवहारविधि, इत्युक्ते शब्दकोशस्य व्यवहारं कर्तुम् अर्हति। पारिभाषिकटीकाः अपि वक्तुम् अर्हति एव। परवर्तीकाले अस्ति व्युत्पत्ति, तत्र प्रकृतिप्रत्ययः, उपसर्गः, सन्धि, समासः, तुलना, पर्यायपदं, विलोमशब्दः, वाक्यप्रयोगः, सारांशः, प्रसङ्गः, उदाहरणम्, एवं प्रकारेण व्युत्पत्ति अथवा व्याख्यानम् अपि कर्तुं वयं पारयामः। अतः एताः त्रयः तिस्रः भवन्ति एव काठिन्यनिवारणार्थम् अस्माकं पद्धतिः इति वक्तुं शक्नुमः एव। सम्प्रति गद्यपाठयोजना कथं भवति तस्मिन् विषये सामान्यरूपेण पूर्वज्ञानपरीक्षणम् इत्युक्ते यद् भवति छात्राणां कियत् ज्ञानम् अस्ति, पूर्वज्ञानपरीक्षणं, प्रस्तावना, उद्देश्यकथनम्, इतः आरम्भः भवति प्रस्तुतीकरणम्, आदर्शवाचनम्, अनुवाचनं, शुद्धिसंशोधनं भवति, काठिन्यनिवारणं भवति। तदुपरान्तं एतावत्पर्यन्तं ज्ञातवन्तः। अनन्तरं प्रस्तुतीकरणसोपाने भवति बोधप्रश्नः, मौनवाचनं कर्तुम् अर्हति शिक्षकः, विचारविश्लेषणात्मकप्रश्नान् पृच्छति, विषयस्य सारांशं वदति, अनन्तरं पुनरावृत्तिप्रश्नान् पृष्ट्वा गृहकार्यं प्रदाय कक्षां समापयति एव। सम्प्रति गद्यशिक्षादानकाले काश्चन समस्याः सन्ति, तासां समाधानं कथं भवति तस्मिन् विषये सामान्यरूपेण पश्यामः एव। गद्यशिक्षादानकाले वयं पश्यामः अधिकाधिकः केचन शिक्षकाः भवन्तु अथवा छात्राः भवन्तु, त्वरया पठन्ति, शीघ्रं पठन्ति। अतः शीघ्रं पठनीयं न पठनीयं, शीघ्रं कदापि गद्यशिक्षादाने न पाठनीयं, न शिक्षकस्य पठनीयं न तु छात्राणां पठनीयं। यदि शिक्षकः यदि क्षिप्रगत्या पठति छात्राणाम् अवगमनं भवति, छात्रः यदि शीघ्रं पठति चेत् स्वस्य अपि तस्य अवगमनं न भवति। अतः शीघ्रं गद्यशिक्षादाने सर्वदा ध्यानं दातव्यं।
कदापि त्वरया न पठनीयं, न पाठनीयम् अपि। अस्पष्टं धीरस्वरेण अपि न पठनीयं। गद्यं पठति चेत् तत्र अस्पष्टविषये अपि न भवेत्। केचन भवन्ति बहु क्षिप्रगत्या पठन्ति। यदा अहमपि दृष्टवान्, कश्चन विज्ञानशिक्षकः एकवारं मां मिलितवान्, तदा सः उक्तवान् एव, स्वस्य विद्यालयस्तरे संस्कृतं शिक्षकः यदा प्रश्नं पृच्छति स्म, बालकशब्दं वदतु, सः क्षिप्रगत्या अवदन्। इत्युक्ते केवलं प्रथमविभक्तिमेव उक्तवान्, अनन्तरं शिक्षकः चिन्तितवान् यत् एषः सम्पूर्णं बालकशब्दम् उक्तवान् इति। कथनस्य अभिप्रायः अस्ति, अस्पष्टं न वक्तव्यं, धीरस्वरेण अपि न वक्तव्यं। गद्यशिक्षादानकाले शिक्षकस्य सर्वदा ध्यानं भवेत्, सर्वदा स्पष्टरूपेण वक्तव्यम्, उच्चस्वरेण वक्तव्यं, पाठनीयमपि। उपस्थापनं सम्यक् भवेत्। यदस्माकम् प्रस्तावना अस्ति, प्रस्तावना पुनश्च विषय उपस्थापनम् उभयोरपि सम्यक्तया भवेत्। अन्यमेकमस्ति, मुख्यप्रसङ्गात् दूरं न गन्तव्यं। पाठयामः रामायणविषये, तत्र कुम्भकर्ण इति विषयः आगच्छति, तस्मिन् काले वयं स्वयम् अधिकं खादामः, स्वयं निद्रां कुर्मः चेत् समस्या भवति। अतः शिक्षादानकाले द्रष्टव्यमेव, नाम मुख्यविषयात् बहिर्न गमनं। विषयः अस्ति राघवस्य लङ्कायात्रा, इदानीं रामायणविषये वयं वदामः, रामस्य पूर्वविषये वदामः चेत् अपि न शोभनीयम्। अतः मुख्यप्रसङ्गात् दूरं न गन्तव्यं। प्रसङ्ग इतरविषयाः अपि अधिकः न वक्तव्यः। प्रसङ्गात् यदि अन्यविषयः अस्ति तथापि न वक्तव्यः, सः विषयः अपि तं विषयमपि न वक्तव्यम्। अत्यधिकव्याकरणचर्चा अपि न करणीया। गद्यशिक्षादानकाले व्याकरणविषये अपि अस्माकं चर्चा न करणीया। केवलं गद्यं नाम तत्र भाषाज्ञानवृद्धिः अस्माकं लक्ष्यं भवति, न तु व्याकरणज्ञानवृद्धिः। अतः भाषाज्ञानछात्राणां कथं वृद्धिः भविष्यति, तदर्थमेव अस्माकं लक्ष्यं दृष्ट्वा एव छात्रान् पाठनीयं। सम्प्रति काश्चन प्रश्नाः सन्ति, तेषां सम्पर्के एव सामान्यरूपेण चर्चां कुर्मः। बहवः प्रश्नाः सन्ति, किञ्चित् शीघ्रमेव समापयामः, अतीव कालः अपि अभवत्। डेस् वाक्यं गद्यं भवति, ब्रूतबन्धरहितम् एव सम्यक् भवति। अत्र ब्रूतबन्धरहितं वाक्यं गद्यम् इति उच्यते। परवर्ती प्रश्नमस्ति, सरलं व्यावहारिकं वाक्यं किम् उच्यते? ये खलु उपस्थिताः सन्ति, उत्तराणि लिखन्तु एव। सरलं व्यावहारिकं वाक्यं किम् इति उच्यते? समीचीनविकल्पः भवति, सरलं व्यावहारिकं वाक्यं गद्यम् इति उच्यते। सरलं व्यावहारिकं वाक्यं गद्यमेव। परवर्ती प्रश्नः अस्ति, डेस् कवीनां निकषं वदन्ति? उत्तरं भवति, गद्यं कवीनां निकषं वदन्ति इति। परवर्ती प्रश्नः अस्ति, कुत्र प्रथमतया गद्यं द्रष्टुं शक्यते? प्रारम्भिकसमये वयं कुत्र गद्यं दृष्टवन्तः? रामायणे, यजुर्वेदे, गीतायां किमपि न। समीचीनम् उत्तरम् अत्र भवति यजुर्वेदे इति। ये केपि पश्यन्ति, उत्तराणि अपि लिखन्तु कमेण्ट् बाक्स् मध्ये। गद्य मुख्यतः कति विधाः? गद्यसाहित्यं कतिषु भागेषु विभक्ताः सन्ति? कतिषु न भवति एव, कति भागेषु विभक्ताः सन्ति? गद्य त्रिषु भागेषु, क्षम्यतां, भागद्वयं भवति। एकम् अस्ति दृश्यं श्रव्यम्, एवं प्रकारेण गद्यं मुख्यतः द्विभागेषु विभक्ताः भवन्ति एव। त्रिषु भागेषु गद्यसाहित्यस्य इतिहासं पश्यामः चेत् तत्र गद्यं त्रिषु भागेषु विभक्तः भवति एव। वैदिकगद्यसाहित्यस्य उदाहरणं किम् अस्ति? वैदिकसाहित्यस्य उदाहरणं भवति उपनिषद, आरण्यकः, सम्यक् विकल्पः अत्र उपनिषद् इति भवति। पौराणिकगद्यसाहित्यं किम् अस्ति? पौराणिकगद्यसाहित्यस्य उदाहरणानि पुराणानि एव भवन्ति अस्माकं, यतोहि उपनिषद् वैदिककाले अस्ति, अर्थशास्त्रं कादम्बरी आधुनिककाले अस्ति, लौकिककाले। शास्त्रीयसाहित्यस्य उदाहरणं, शास्त्रीयसाहित्ये उपनिषद्, पुराणानि, अर्थशास्त्रम्, आरण्यकम्। उपनिषद्, आरण्यकं वैदिककालं, पुराणानि वैदिक मध्यमयुगे अस्ति एव, पौराणिककाले आगच्छति। अतः अत्र सम्यक् उत्तरं भवति किं नाम शास्त्रीयसाहित्यम् इत्युक्ते अर्थशास्त्रमेव सम्यक् भवति। परवर्ती प्रश्नं, गद्यशिक्षादानस्य सामान्यम् उद्देश्यं किम् अस्ति? 2016 तमे वर्षे प्रश्नः अपि आसीत्। गद्यस्य किं? शब्दानुशीलनम् इति वक्तुं शक्नुमः एव। परवर्ती प्रश्नः, गद्यशिक्षणस्य मुख्यम् उद्देश्यं किम् अस्ति? गद्यशिक्षणस्य मुख्यम् उद्देश्यं किं? भाषाज्ञानबुद्धिकरणं, शब्दज्ञानं, पुनश्च भाषाज्ञानम् उपरोक्त सर्वं। समीचीनविकल्पः पश्यामः चेत् अत्र चतुर्थविकल्पः एव समीचीनं भवति। गद्यशिक्षादानस्य सर्वे नाम उद्देश्यानि सन्ति एव। कस्मिन् स्तरे छात्राणां शब्दकोशस्य बुद्धिकरणं शिक्षकस्य लक्ष्यं भवेत्? अत्र सम्यक् विकल्पः भवति प्राथमिकस्तरे एव। मित्राणि, एते एव अद्यतनविषयम् आसीत् एव, पुनश्च एते एव अद्यतनप्रश्नाः आसन्। येषां विषये सम्प्रति चर्चाम् अपि वयं कृतवन्तः। आशा करोमि भवन्तः अपि सकुशलं चर्चासत्रे अपि भागं गृहीतवन्तः।
पुनः मिलामः मित्राणि अन्यस्मिन् सत्रे।